नमस्सर्वेभ्यः। व्योमसंस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे तृतीयाध्यायस्य चतुर्थः पाठः। अद्य वयं हरिशब्दस्य तृतीया चतुर्थी विभक्तिरूपाणि कथं सिद्ध्यन्ति इति पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इकारान्त पुल्लिङ्ग सामान्य शब्दस्य हरिशब्दस्य रूपाणि अस्माभिः अधीयमानानि सन्ति। तत्र सूत्रद्वयं विशिष्य अधीतम्। जसि परे जसि च इति सूत्रेण ह्रस्वस्य अङ्गस्य गुणः भवति, अतः इकारस्य एकारादेशः, ततः अयादेशे कृते हरयः इति रूपं सिद्ध्यति। सम्बुद्धौ हे हरि स् इत्यत्र ह्रस्वस्य गुणः इत्यनेन गुणादेशे कृते हे हरे स्, ततः एङन्तत्वात् एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सुलोपे हे हरे इति रूपं सिद्ध्यति। अन्यत्र विशेषः नास्ति। सौ ऋत्वविसर्गौ औ प्रत्यये पूर्वसवर्णदीर्घः, अम् प्रत्यये अमिपूर्वः, शस् प्रत्यये पूर्वसवर्णदीर्घः, ततः तस्मात् छसोनः पुंसि इति नत्वम् इति कार्याणि भवन्ति। इदानीम् अग्रे गच्छामः। तृतीया विभक्तिरूपं द्रष्टुम् अस्माभिः एकं सूत्रं ज्ञातव्यं। तदर्थम् एका संज्ञा ज्ञातव्या अस्ति, घि संज्ञा इति। एतत् संज्ञाद्वयं, नदी इति एका संज्ञा, घि इति एका संज्ञा। प्रथमाध्यायस्य चतुर्थपादे आदौ एव एतत् संज्ञाद्वयं दीयते पाणिनिना। नदीसंज्ञाविधायकानि चत्वारि सूत्राणि सन्ति। यूस्त्र्याख्यौ नदी, नेयङ्मङ्स्थानावस्त्री, वामी ङिति ह्रस्वश्च इति। ततः शेषोघ्यसखी पतिस्समास एव षष्ठीयुक्तश्छन्दसि वा इति त्रीणि सूत्राणि घिसंज्ञाविधायकानि सन्ति। आकडारादेका संज्ञा इति एकसंज्ञाधिकारे एतत् संज्ञाद्वयमपि दीयते। अतः यत्र नदीसंज्ञा भवति तत्र घिसंज्ञा न भवति, यत्र घिसंज्ञा भवति तत्र नदीसंज्ञा न भवति इति ज्ञातव्यम्। एकस्य एकैव संज्ञा भवति इति। एतत् संज्ञाद्वयमपि मुख्यतः सुबन्तरूपसिद्धौ उपयोगि भवति। नदीसंज्ञा विशिष्य स्त्रीलिङ्गशब्देषु बहुत्र उपयुज्यते। घिसंज्ञा तु लिङ्गत्रये अपि प्रवर्तते। एतानि सर्वाणि सूत्राणि अधुनैव अस्माभिः नाधीयन्ते। केवलम् अवगमनार्थम् एवं नदीसंज्ञा सूत्राणि घिसंज्ञा सूत्राणि सन्ति इति। इदानीं वयं घिसंज्ञाविधायकं सूत्रं शेषो घ्यसखि इति पश्यामः। प्रथमाध्याये चतुर्थपादे सप्तमं सूत्रं। शेषः इति प्रथमान्तं, घि इति प्रथमान्तं, असखि इत्यपि प्रथमान्तं। ह्रस्वः इति अनुवर्तते ङिति ह्रस्वश्च इति सूत्रात्। यूस्त्र्याख्यौ नदी इत्यतः यू इत्यपि अनुवर्तते। संज्ञासूत्रमस्ति घिसंज्ञा विधायकम्। शेषः इति पदमस्ति नदीसंज्ञकात् भिन्नः इत्यर्थः। अस्य विषये किञ्चिदग्रे पश्यामः। यू इति ई उ अनयोः मेलनं भवति। ई प्लस् उ इति अस्ति चेत् इको एणचि इत्यनेन ईकारस्य यकारादेशे कृते यू इति भवति। ईकार उकारौ इत्यर्थः। ह्रस्वः यू इत्युक्ते ह्रस्वौ इकार उकारौ। अतः ह्रस्वः यू घि इति सूत्रार्थः। ह्रस्व इकारान्त उकारान्त शब्दानां घि इति संज्ञा भवति। कदा भवति? असखि, न सखी असखी।
सखीशब्दस्य न भवति सखीशब्दं विहाय अन्येषां ह्रस्व इकारान्त उकारान्त शब्दानां घि इति संज्ञा भवति। स्मर्तव्यम् अत्र प्रत्ययस्य अपेक्षा नास्ति। भसंज्ञायां पदसंज्ञायां च प्रत्यये परे संज्ञा विहिता। अत्र प्रत्ययस्य अपेक्षा नास्ति, केवल प्रातिपदिकस्य शब्दस्यैव संज्ञा दीयते। ह्रस्व इकारान्तः शब्दः अथवा ह्रस्व उकारान्त शब्दः। ह्रस्वौ यौ इदुतौ। इत् इत्युक्ते इकारः, उत् इत्युक्ते उकारः। तत्र स्पष्टप्रतिपत्त्यर्थम् इदुतौ इति दीयते। ह्रस्वौ यौ इदुतौ तदन्तम् अर्थात् ह्रस्व इकारान्तं ह्रस्व उकारान्तं च सखीवर्जं सखीशब्दं विहाय घि संज्ञं भवति। घि इति संज्ञां प्राप्नोति इत्यर्थः। अत्र शब्दस्वरूपम् इति विशेष्यम् अध्याह्रियते। सूत्रे विशेष्यपदं किमपि नास्ति, केवलं ह्रस्वः इकार उकारः इत्यस्ति, किन्तु शब्दस्वरूपम् इति अध्याहृत्य ह्रस्वः इति यु इति तस्य विशेषणम् इति व्याख्यानं क्रियते। इदं च व्याख्यानबलादेव ज्ञायते। अतः तदन्तविधिः। अत एव ह्रस्वौ यौ इदुतौ तदन्तम् इत्युच्यते। तदन्तविधिः नास्ति चेत् किं भवति? ह्रस्व इकारस्य घिसंज्ञा ह्रस्व उकारस्य घिसंज्ञा इति अर्थः स्यात्, किन्तु सः अर्थः नेष्यते। केवलस्य इकारस्य उकारस्य वा इयं संज्ञा न, अपि तु इकारान्तस्य शब्दस्य उकारान्तस्य शब्दस्य संज्ञा भवति। तर्हि आहत्य कः सूत्रार्थः? ह्रस्व इकारान्त उकारान्त शब्दस्वरूपस्य घिसंज्ञा भवति, सखी शब्दस्य तु न भवति इति। ततः पूर्वं तत्र ह्रस्वौ यौ उदितौ तदन्तं सखिवर्जं घिसंज्ञम् इति सूत्रार्थः। ततः पूर्वं लघुकौमुद्याम् एकं वाक्यं दीयते, शेष इति स्पष्टार्थम्। अत्र शेषोघ्यसखी इत्यत्र शेषः इति यः शब्दः प्रयुज्यते तस्य विशिष्य कोऽपि अर्थः अथवा प्रामुख्यं नास्ति, स्पष्टप्रतिपत्त्यर्थम् एव दीयते। It is just for clarity. It is not essential for the meaning of this sutra. इत्यर्थे शेष इति स्पष्टार्थम् इति दीयते। किमर्थं? किम् अस्य वाक्यस्य तात्पर्यम् इति चेत्, वयं सिद्धान्तकौमुदीं पश्यामः चेत् अस्यैव सूत्रस्य अर्थः, शेषोघ्यसखी इति सूत्रस्य अर्थः अनदीसंज्ञौ ह्रस्वौ यौ इदुतौ तदन्तं सखिवर्जं घिसंज्ञं स्यात् इत्यस्ति। सिद्धान्तकौमुद्याः सूत्रार्थस्य लघुसिद्धान्तकौमुद्याः सूत्रार्थस्य कः भेदः इति चेत्, अनदीसंज्ञौ इति शब्दः अत्र नास्ति। अनदीसंज्ञौ इति शब्दः शेषशब्दस्य अर्थः, किन्तु तत् विशिष्य वक्तव्यं नास्ति इति लघुसिद्धान्तकौमुदीकारस्य मतं। किमर्थं? शेषः इत्युक्ते किं? शास्त्रे उक्तादन्यः शेषः इत्युच्यते। पूर्वं किञ्चित् कैश्चित् सूत्रैः किञ्चित् उच्यते, तदनन्तरं शेषः इत्युक्ते यत् उक्तमस्ति तद्विहाय अन्यत्र इत्यर्थः भवति। सामान्यमेकम् उदाहरणं वदामि। यद्यपि तानि सूत्राणि अस्माभिः नाधीतानि, तत्र क्रियापदेषु प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इत्यस्ति। तत्र किं सूत्रमस्ति? युष्मद्युपपदे मध्यमः, अस्मद्युपपदे उत्तमः, शेषे प्रथमः इति सूत्रत्रयमस्ति। पाणिनिः किं वदति? युष्मद् शब्दः अस्ति चेत्, समानाधिकरण्यम् इत्यादि अस्ति,
सामान्यतः युष्मद् शब्दः अस्ति चेत् मध्यमपुरुषः, अस्मद् शब्दः अस्ति चेत् उत्तमपुरुषः, अन्यत्र सर्वत्र युष्मदस्मद् शब्दौ विहाय अन्यत्र सर्वत्रापि प्रथमपुरुषः भवति इति वक्तुं शेषे प्रथमः इति सूत्रं करोति। शेषः इत्युक्ते किम्? उक्तात् अन्यः। किम् उक्तम्? युष्मत् शब्दस्य योगे मध्यमपुरुषः उक्तः, अस्मत् शब्दस्य योगे उत्तमपुरुषः उक्तः। तत् उभयं यत्र नास्ति तत्र सर्वत्रापि प्रथमपुरुषः भवति इति तात्पर्यम्। एवं शेषः इत्युक्ते उक्तात् अन्यः। अत्र किमस्ति? अत एव आदौ तत्र प्रकरणं प्रदर्शितं। यूस्त्र्याख्यौ नदी वामीङ् इति ह्रस्वश्च इत्यादिभिः सूत्रैः नदीसंज्ञा उक्ता पाणिनिना। तद् उक्त्वा शेषः इत्युक्ते कः अर्थः भवति? यत्र पूर्वतनसूत्रैः नदीसंज्ञा न भवति तत्र घिसंज्ञा भवति इति तात्पर्यम्। तदर्थमेव शेषः घी। अत्र सर्वत्र नदीसंज्ञा भवति, अन्यत्र यत्र नदीसंज्ञा नास्ति तत्र घिसंज्ञा भवति इति पाणिनेः आशयः। शेषं न वदति चेदपि, अर्थात् सूत्रे शेषः इति न वदति चेदपि एतानि सर्वाणि सूत्राणि एकसंज्ञाधिकारे सन्ति। आकडारात् एका संज्ञा इत्यनेन एकस्य एकैव संज्ञा इति यदा नियमः क्रियते तदा नदीसंज्ञा भवति, तन्नास्ति चेदेव घिसंज्ञा इति अर्थः स्वयं सिद्धः भवति। तदर्थं शेषग्रहणं नापेक्ष्यते इति अस्याः पङ्क्तेः आशयः। शेष इति स्पष्टार्थम्। He is not arguing with the fact that ghisamnya applies only when there is no nadi samnya. That is a fact. We have nadi samnya, we have ghisamnya. Wherever there is nadi samnya, ghisamnya will not apply. It will apply only in cases where there is no nadi samnya. So the sutrartha given in the Siddhanta Kaumudi is correct. Anadi samnyau hrasvau yau vidutau tadantam sakhivarjam ghisamnyam syat. Where there is a hrasva ikaranta or ukaranta shabda which does not have nadi samnya, there it gets ghisamnya. But the argument that the Laghu Kaumudi is making is to convey this meaning, that ghisamnya does not overlap with nadi samnya. Panini does not specifically need to say sheshaha. Even if he just says ghi asakhi, by the power of ekasamnya adhikara, overlap of samnyas will be prevented. Only one samnya will automatically apply. So we have already seen anavakasha based on the avakasha. So whichever has a smaller domain will apply first, and wherever that has not applied, the other samnya will apply. So that distinction between nadi samnya and ghisamnya is already possible because they have been placed in the ekasamnyadhikara. So the word sheshaha here is not essential. Even if we remove the word shesha from the sutra, it will not cause any problem in interpretation. That is what he means by shesha iti spashtartham. It just clarifies the meaning, that it makes it explicitly states that other than nadi samnya you have ghisamnya, but it is not essential. Shesha iti spashtartham hrasvau yau idutau tadantam sakhivarjam ghisamnyam. Idanim kasya kasya bhavati ghisamnya iti pashyamah chet hrasva ikaranta ukaranta shabdaha लिंगत्रये अपि, यतोहि लिंगभेदः नोक्तः, लिंगत्रये अपि ह्रस्व इकारान्त उकारान्त शब्दानां घिसंज्ञा संभवति। तत्र नपुंसकलिंगे सर्वेषाम् इकारान्त उकारान्त शब्दानां घिसंज्ञा भवति। स्त्रीलिंगे पूर्वतनसूत्रेण
ङिति ह्रस्वश्च इत्यनेन ह्रस्वान्तशब्दानां स्त्रीलिङ्गशब्दानां ङित्सु प्रत्ययेषु विकल्पेन नदीसंज्ञा विहिता अस्ति। तत्सूत्रं वयम् अग्रे पठिष्यामः, इदानीं चिन्ता मास्तु। ङित्सु प्रत्ययेषु परेषु ह्रस्व इकारान्त उकारान्त स्त्रीलिङ्गशब्दानां विकल्पेन नदीसंज्ञा भवति। अतः नदीसंज्ञा पक्षे घिसंज्ञा नास्ति। अतः विकल्पेन नदीसंज्ञा भवति स्त्रीलिङ्गे ङित्सु प्रत्ययेषु परेषु, अन्यत्र सर्वत्र नित्यं घिसंज्ञा भवति। पुल्लिङ्गे तत्र असखी इति निषेधः अस्ति। कस्य न भवति इति मुख्यतः ज्ञातव्यम्। असखी इति निषेधः सूत्रे एव दीयते, शेषोघ्यसखी इत्यनेन। अतः सखी शब्दस्य घिसंज्ञा न भवति। अपि च अग्रे वयं पश्यामः, पतिशब्दस्यापि समासः नास्ति चेत् केवलस्य पतिशब्दस्य घिसंज्ञा न भवति। अन्येषां सर्वेषां सामान्यशब्दानां घिसंज्ञा भवति। समासे पतिशब्दः अस्ति चेत्, अर्थात् श्रीपति, भूपति, नरपति इत्यादि तेषां सर्वेषामपि घिसंज्ञा भवति। सखीशब्दस्यापि समासः क्रियते चेत्, सुसखी, अतिसखी इत्यादि शब्दाः सन्ति, तत्रापि घिसंज्ञा भवति। सो इन् पुल्लिङ्ग घिसंज्ञा will not apply for two words. One is Sakhi and one is Pati. Other than that, the ghisamnya applies for all hrasva ikaranta and ukaranta pullinga shabdas, hrasva ikaranta and ukaranta napumsakalinga shabdas. In strilinga, all shabdas will get ghisamnya, but because of another sutra, in ङित् pratyayas, the ghisamnya is optional. So there is both ghisamnya and nadisamnya. That's why for words like say mati, there are two forms, matyai mataye, matyaha matehe. One form is like hari shabda, which is because of the ghisamnya. Another form is when there is no ghisamnya. So we will see all those details later. I am just summarizing for reference. So once we go to those shabdas and come back, this table will be much clearer. For now, all you need to know is hrasva ikaranta ukaranta shabdanam ghisamnya bhavati, sakhi shabdasya na bhavati, pati shabdasya na bhavati. Kimartham ghisamnya? Sarvasu samnyasu ayam prashnah bhavati. Kaapi samnya kevalam namakaranaartham paninina na kriyate. तत्र संज्ञा अस्ति चेत् संज्ञायाः प्रयोजनानि भवन्ति। घिसंज्ञायाः अपि बहूनि प्रयोजनानि सन्ति। घेर्ङिति, अच्च घेः, आङो नास्त्रियां, सर्वत्र घेः। घेः इति घि शब्दस्य षष्ठी। द्वन्द्वे घि इत्यत्र घि इति ग्रहणमस्ति। एवं बहुषु सूत्रेषु घिसंज्ञा प्रयुज्यते। तत्र सुबन्तप्रकरणे यानि सूत्राणि, विशिष्य एतानि आदौ उल्लिखितानि त्रीणि सूत्राणि सुबन्तरूपाणां सिद्धौ उपयुज्यन्ते। अतः अग्रे एतानि सूत्राणि वयं पठामः। आङो नास्त्रियाम् इति सूत्रं सप्तमाध्याये तृतीयपादे, शतोत्तरं 20तमं सूत्रम्। आङः ना अस्त्रियाम् इति पदच्छेदः। घेः इति अनुवर्तते। घेः इति पञ्चमी, आङः इति षष्ठी, ना इति प्रथमा, अस्त्रियाम् इति सप्तमी। घेः परस्य आङः ना स्यात् अस्त्रियाम्। आङ् इत्युक्ते किम् इति इदानीं प्रश्नः। तदेव मूले दीयते। आङ् इति टा संज्ञा। अस्माभिः ज्ञायते पाणिनेः पूर्वकाले अपि वैयाकरणाः आसन्। ततः पूर्वमपि व्याकरणमासीत्, भिन्नभिन्नव्याकरणपद्धतयः आसन्। तेषां वैयाकरणानां
कानिचन कार्याणि काश्चन संज्ञाः पाणिनिना अपि उपयुज्यन्त एव। एवं पाणिनेः पूर्वकाले यः तृतीया विभक्तौ एकवचनप्रत्ययः तस्य आङ् इति नाम आसीत् इति व्याख्यानैः वयं ज्ञातुं शक्नुमः। तदेव उपयुज्य पाणिनिः अत्र आङ्ः इति वदति। तस्मात् पूर्वतनवैयाकरणाः तं प्रत्ययं यः प्रत्ययः अस्ति टा इति पाणिनिना कृतं स एव प्रत्ययः तैः आङ् इति व्यवह्रियमाणः आसीत्। टा प्रत्ययः प्राचीनवैयाकरणैः आङ् इति व्यवह्रियते स्म। तदेव अत्र पाणिनिना प्रयुक्तमस्ति इति व्याख्यानैः वयं जानीमः। अतः आङ्ः इत्युक्ते टा प्रत्ययस्य इत्यर्थः। घिसंज्ञकात् परस्य टा प्रत्ययस्य ना इति आदेशः भवति इति सूत्रार्थः। कदा भवति? अस्त्रियां, स्त्रीलिङ्गे न भवति, पुल्लिङ्गे नपुंसकलिङ्गे च भवति। तेन किं रूपं सिद्ध्यति? हरिणा। हरिशब्दात् टा प्रत्ययः, तत्र प्रत्ययस्य ना इति आदेशः क्रियते आङ्ो ना स्त्रियाम् इत्यनेन हरि ना। अत्र रेफः अस्ति इत्यतः अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन नकारस्य णत्वं भवति हरिणा इति रूपम्। एकं वक्तुमिच्छामि, इतः परं यत्र इत् संज्ञा अस्ति सुप्रत्ययेषु तत्र मया अत्र स्लैड् मध्ये पृथक् न प्रदर्श्यते, right? So I am assuming that all of you are very comfortable by now with it samnya. So we will just be showing it in bracket. So this means hari, the pratyaya was ta, but once we have removed the it samnya, what remains is a, right? So it is a standard accepted abbreviated method of showing prakriya. So wherever there is a particle in brackets and something outside, so the one in brackets is the one with it samnya. Once we delete all the it samnya letters, what remains is written outside, right? So we are assuming that, so the chutu, tasya lopaha, everything is done and we are left with a, right? So this is fine for practice. When you are writing for an exam, please do mention the it samnya and lopa separately, but otherwise, see, the whole intention of writing prakriya is for us to understand and remember, right? So it is just conventional. So while writing or while practicing, it's absolutely fine to put it this way. So hari a pratyayasya nadeshaha hari na, and then atkupvangnam vyavayepi harina. हरिभ्यां हरिभिः इत्यत्र किमपि नास्ति, केवलं मृत्वं विसर्गः इति। इदानीं चतुर्थी विभक्तौ पुनः घिसंज्ञाम् आश्रित्य एकं सूत्रं प्रवर्तते, घेर् ङिति इति। सप्तमाध्याये तृतीयपादे शतोत्तरमेकादशं सूत्रं। घेः ङिति इति पदद्वयं, घेः इति षष्ठी, ङिति इति सप्तमी। सुपि इति अनुवर्तते, गुणः इति अनुवर्तते। घिसंज्ञस्य ङिति सुपि गुणः इति सूत्रार्थः। हरि ङे प्रत्ययः, ङित् प्रत्ययान् वयं जानीमः। ङे ङसि ङस् ङि इति चत्वारः ङित् प्रत्ययाः सन्ति। चतुर्थी, पञ्चमी, षष्ठी, सप्तमी एकवचनान्तप्रत्ययाः। तेषु प्रत्ययेषु परेषु घिसंज्ञकस्य गुणः भवति। अत्र इकारस्य गुणः एकारः। अतः हरि ए इति स्थिते घेर् ङिति इत्यनेन गुणे कृते हरे ए यान्तवान्तादेशसन्धेः अथवा अयादिसन्धेः बहु प्रसिद्धम् इदम् उदाहरणम्। हरे ए हरये इति उदाहरणं दीयते।
तस्मिन् स्तरे एतत् किम् इति अवगन्तुं किञ्चिदिव क्लेशः स्यात्। हरिशब्दः, तत्र हरिशब्दस्य घेर्ङिति इत्यनेन गुणे कृते हरे ए इति भवति। ततः एकारस्य एचोयवायावः इत्यनेन अयादेशे कृते हरये इति भवति। हरिभ्यां हरिभ्यः इत्यत्र तु विशेषः कोऽपि नास्ति। एतावता अस्माभिः हरिशब्दे नूतनतया एतानि सूत्राणि अधीतानि। जसि च इत्यनेन, ह्रस्वस्य गुणः इत्यनेन, घेर्ङिति इत्यनेन च गुणः विधीयते। So all these three sutras give guna, इकारस्य एकारादेशः। किन्तु स्मर्तव्यं, जसि च ह्रस्वस्य गुणः इति ह्रस्वान्तस्य अङ्गस्य गुणः विधीयते। घेर्ङिति इत्यत्र तु घिसंज्ञकस्य गुणः विधीयते। अग्रे वयं जानीमः, यत्र घिसंज्ञा नास्ति तत्र घेर्ङिति इति न प्रवर्तते। जसि च ह्रस्वस्य गुणः इति तु भवितुम् अर्हति। शेषोघ्यसखी इत्यनेन घिसंज्ञा विहिता। ह्रस्व इकारान्त उकारान्त शब्दानां घिसंज्ञा भवति। घिसंज्ञाम् आश्रित्य टा प्रत्ययस्य नादेशः विधीयते आङ्गोनास्त्रियाम् इति सूत्रेण हरिणा इति रूपं सिद्ध्यति। एवमेव घिसंज्ञाम् आश्रित्य ङित्सु प्रत्ययेषु गुणः विधीयते। हरे ए हरये इति रूपं सिद्ध्यति। मूलं पठामः। शेषोघ्यसखि, शेष इति स्पष्टार्थं, ह्रस्वौ यौ इदुतौ तदन्तं सखिवर्जं घिसंज्ञम्। आङ्गोनास्त्रियां, घेः परस्य आङः ना स्यात् अस्त्रियाम्, आङिति टा संज्ञा। हरिणा हरिभ्यां हरिभिः। घेर्ङिति, घिसंज्ञस्य ङिति सुपि गुणः। हरये हरिभ्यां हरिभ्यः। अग्रिमपाठे हरिशब्दस्य अवशिष्टानि रूपाणि वयं पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।